वंदे शंभुमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नकभूषणं मृगधरं वंदे पशूनां पतिं वंदे सूर्यशशाङ्कवह्निनयनं वंदे मुकुन्दप्रियं वंदे भक्तजनाश्रयं च वरदं वंदे शिवं शङ्करं शान्तं पद्मासनस्थं शशिधरमकुटं पंचवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशमभयदं दक्षभागे वहन्तं नागं पाशं च खण्डां प्रलयहुतवहं साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिभं श्रीपार्वतीशं नमामि। श्रीपार्वतीग्रेकां व्रजस्वां देवता परब्रह्मणे नमो नमः ध्यायामि। अथ सद्योजातं प्रवृत्त्यावाहयामि। सद्योजाताय वै नमो नमः आसनं समर्पयामि। भवे भवेनादिपाद्यं समर्पयामि। अति भवे भवस्वां तीर्घं समर्पयामि। भगवद्भवाय नमः आसनं समर्पयामि। वामदेवाय नमः इति स्नानम्। ओम नमस्ते रुद्रमन्यवपुतो दैशवे नमः। नमस्ते नपुषन्वने बाहुभ्यां मृते नमः। या दैश्वतमाशकुं बभूवते तनुः शिवा सर्वया जातवतया नौनुप्रमणया या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशुण्डापचाकशीः गिरिशुण्डाहस्तैः प्रत्यस्थावतामसि यथा नः सर्वमित्येक्ष्मकं सुमनासतु अध्यवोदधि वक्ता प्रथमो देव्योऽभिषकुं अहीगुश्च सर्वाञ्जम्भयन् सर्वाश्रयाशधान्यः असो यस्ताम्रो अरुणुत बुद्धस्य मंगलः हे जयमागं रुद्राभितो दिक्षजातः आदर्शन्नदुषुनिदहार्यः तैनं विश्वा भूतानि सदृष्टो मृडयादनः नमोऽस्तनीलग्रीवायितः स्राक्षाय मिक्षे अथो ये अस्य सर्वानोहन्तेभ्यो प्रणक्त विश्वतः अथो यशुचिस्तवारे अस्पन्निधे हितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय कृषीमते पतये नमो नमो रुद्राय काविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याजवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्मृतायोषधीनां पतये नमो नमः उच्चैर्घोषाय कर्मदयिते पत्तीनां पतये नमो नमः कृत्सनवीताय स्तेनानां पतये नमो नमो निषङ्गिनैषधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषेधवे प्रजराय सुमुखं त्रिनेत्रं जटाधरं पार्वती वामभागं सदाशिवं रुद्रमनन्तरूपं चिदम्बरेशं हृदि भावयामि। वाचामतीतं फणिभूषणाङ्गं गणेशतातं धनस्य मित्रं कन्दर्पनाशं कमलोत्पकाशं चिदम्बरेशं हृदि भावयामि। रमेशवन्द्यं व्रजदात्रिनाथं श्रीवामदेवं भवदुःखनाशं रक्षाकरं राक्षसपीडितानां चिदम्बरेशं हृदि भावयामि। देवादिदेवं जगदेकनाथं देवेशवन्द्यं शशिकाण्डचूडं गौरीसमेतं कृतवेङ्कटक्षं चिदम्बरेशं हृदि भावयामि। वेदान्तवेद्यं सुरवै
हृदि भावयामि हे माद्रिजापं त्रिगुणात्मभावं गुहात्मजं व्याघ्रपुरे समाद्यं श्मशानवासं वृषवाहनादं चिदम्बरेशं हृदि भावयामि आद्यन्तशून्यं त्रिपुरादिमीशं नन्दीशभोग्यस्तुतिवैभवाद्यं समस्तदेवै परिपूजिताग्र्यं चिदम्बरेशं हृदि भावयामि तमेव भान्तम् अनुभूति सर्वम् अनेकरूपं परमार्थमेकं पिनाकपाणिं भवनाशहेतुं चिदम्बरेशं हृदि भावयामि विश्वेश्वरं नित्यमनन्तमाद्यं त्रिलोचनं चन्द्रकलावतंसं पतिं पशूनां हृदि सन्निविष्टं चिदम्बरेशं हृदि भावयामि कर्पूरगात्रं कमनीयनेत्रं कंसारिमित्रं कमलेतुवक्त्रं गन्धर्वगात्रं कमलेशमित्रं चिदम्बरेशं हृदि भावयामि दिगम्बरं शङ्खसितल्पहासं कपालिनं शूलिनम् अप्रमेयं नागात्मजवक्त्रपयोजसूर्यं चिदम्बरेशं हृदि भावयामि दिगम्बरं शङ्खसितल्पहासं कपालिनं शूलिनम् अप्रमेयं नागात्मजवक्त्रपयोजसूर्यं चिदम्बरेशं हृदि भावयामि चिदम्बरेशं हृदि भावयामि चिदम्बरेशं हृदि भावयामि సాగరమీదుట నీదరిజేరుట శంభో నీలీలా భవసాగరమీదుట నీదరిజేరుట శంభో నీలీలా విధియే మారుట నీలీలా దుర్విధియే మారుట నీలీలా మారదు భక్తి మారదు భావము మారదు నీ భజన
మారదు భక్తి మారదు భావము మారదు నీ భజన విధియే మారుట నీ లీల దుర్విధియే మారుట నీ లీల విధి తానెదురై వినాశకరమై నిరాశ బలమై నిస్పృహమయమై ఆశాపూరిత జీవిత యాత్ర అకాల